ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषु शिवतमा शिवं बभूवते धनुः। शिवा शरव्या तवतयानो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिजाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरत्रतां कुरु माहिगंसीः पुरुषं जगत। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगसुमना असद। अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिषग। ऐज्ञश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुण उत बभृत्सुमङ्।